अथ श्रीविल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणं त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कौमिलैः शुभैः शिवपूजां करिष्यामि विल्वपत्रं शिवार्पणम् अखण्डविल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो विल्वपत्रं शिवार्पणम् सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं विल्वपत्रं शिवार्पणं दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं विल्वपत्रं शिवार्पणं लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं विल्ववृक्षं प्रयच्छामि विल्वपत्रं शिवार्पणं दर्शनं विल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं विल्वपत्रं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय विल्वपत्रं शिवार्पणं विल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीविल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणं त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कौमिलैः शुभैः शिवपूजां करिष्यामि विल्वपत्रं शिवार्पणम् अखण्डविल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो विल्वपत्रं शिवार्पणम् सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं विल्वपत्रं शिवार्पणं दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं विल्वपत्रं शिवार्पणं लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं विल्ववृक्षं प्रयच्छामि विल्वपत्रं शिवार्पणं दर्शनं विल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं विल्वपत्रं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय विल्वपत्रं शिवार्पणं विल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीविल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणं त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कौमिलैः शुभैः शिवपूजां करिष्यामि विल्वपत्रं शिवार्पणम् अखण्डविल्वपत्रेण
पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणम् सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणम् दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम् लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि बिल्वपत्रं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणम् सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणम् दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम् लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि बिल्वपत्रं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीबिल्वाष्टकम् त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणम् सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणम् दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम् लक्ष्म्याः स्तन उत्पन्नं
महादेवस्य च प्रियं बिल्ववृक्षं प्रयक्ष्यामि बिल्वपत्रं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीबिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणं सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणं दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं बिल्वपत्रं शिवार्पणं लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयक्ष्यामि बिल्वपत्रं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीबिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणं सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणं दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं बिल्वपत्रं शिवार्पणं लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयक्ष्यामि बिल्वपत्रं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय बिल्वपत्रं शिवार्पणं बिल्वाष्टकमिदं पुण्यं
यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीविल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणं। त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि विल्वपत्रं शिवार्पणम्। अखण्डविल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो विल्वपत्रं शिवार्पणम्। सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं विल्वपत्रं शिवार्पणम्। दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं विल्वपत्रं शिवार्पणम्। लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं विल्ववृक्षं प्रयक्ष्यामि विल्वपत्रं शिवार्पणम्। दर्शनं विल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं विल्वपत्रं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय विल्वपत्रं शिवार्पणम्। विल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीविल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणम्। त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि विल्वपत्रं शिवार्पणम्। अखण्डविल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो विल्वपत्रं शिवार्पणम्। सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं विल्वपत्रं शिवार्पणम्। दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं विल्वपत्रं शिवार्पणम्। लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं विल्ववृक्षं प्रयक्ष्यामि विल्वपत्रं शिवार्पणम्। दर्शनं विल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं विल्वपत्रं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय विल्वपत्रं शिवार्पणम्। विल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्। अथ श्रीविल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चात्रयायुधं त्रिजन्मपापसंहारं विल्वपत्रं शिवार्पणम्। त्रिशाखैर्विल्वपत्रैश्च ह्यश्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि
विल्वपत्रं शिवार्पणम् अखण्डविल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो विल्वपत्रं शिवार्पणम् सालग्रामशिलामेका विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं विल्वपत्रं शिवार्पणम् दन्तकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानं विल्वपत्रं शिवार्पणम् लक्ष्म्याः स्तन उत्पन्नं महादेवस्य च प्रियं विल्ववृक्षं प्रयच्छामि विल्वपत्रं शिवार्पणं दर्शनं विल्ववृक्षस्य स्पर्शं पापनाशनम् अघोरपापसंहारं विल्वपत्रं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय विल्वपत्रं शिवार्पणम् विल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात्।